श्री सुब्रह्मण्यकवचस्तोत्रम् अस्य श्री सुब्रह्मण्यकवचस्तोत्रमहामन्त्रस्य ब्रह्म ऋषिः अनुष्टुप्छन्दः श्रीसुब्रह्मण्यो देवता ॐ नम इति बीजम् भगवत इति शक्तिः सुब्रह्मण्याय इति कीलकम् श्रीसुब्रह्मण्यप्रसादसिद्ध्यर्थे जपे विनियोगः करन्यासः ङ्गुष्ठाभ्यां नमः ॐ श्रीं तर्जनीभ्यां नमः ॐ सूं मध्यमाभ्यां नमः ॐ सैं अणामिकाभ्यां नमः ॐ सौं कनिष्ठिकाभ्यां नमः ॐ सः करतलकरपृष्ठाभ्यां नमः अङ्गन्यासः ॐ शां हृदयाय नमः ॐ श्रीं शिरसे स्वाहा ॐ सूं शिकायै वषट् ॐ सैं कवचाय हुं ॐ सौ ौ नेत्रयाय वंषट्राय पट ॐमिति दिग्बन्ध्यानम् ध्यानं वदनं केयूरहारादिभिः दिव्यैराभरणेर्विभूषिततनुं स्वर्गादिसौख्यप्रदम् अम्बोजाभयशक्तिकुक्कुटदरं रक्ताङ्गरागोज्वलं सुब्र ्रह्मण्यमुपास्मही प्रणमताम्भीतिप्रणाशोद्यतं सुब्रह्मण्यो ग्रतः पातु सेनानीः पातु पृष्ठतः गुहो मां दक्षिणे पातु वह्निजं पातु वामतः शिरः पातु महासेनस्कन्दो रक्षे ललाटकं नेत्रो मे द्वादशाक्षश्च श्रोत्रे रक्षतु विश्वभृत् मुखम मे मुख पासी का शकरात्मज ष्टौ वल्ली पतिः पातु जिह्वां पातु षडाननः नेवसेनापतिर्दन्तान् शुभुकम्बहुलात्मजः कण्ठं नारकजित्पातु बाहुद्वादशबाहुमान् हस्तौ शक्तिधरः पातु वक्षः पातु शरोद्भवः हृदयम्बक् निभुः पातु कुक्षिं पात्वाम्बिकासुतः नाभिं शम्भुसुतः पातु कटिं पातु हरात्मजः ऊरू पातु गजारूढो जानु मे जानवी सुतः जङ्गे विशाखो मे पातु पादौ मेषिकिवाहनः सर्वाण्यङ्गानि भूतेश सर्वधातुश्च पावकिः सन्ध्याकाले निशीतिन्यां दिवा प्रातर्जलेग्निषु दुर्गमे च महारण्ये राजद्वारे महाबये तुमुलेरन्यमद्ये च सर्वदुष्टमृगादिषु चोरादिसाध्वसेवेद्ये ज्वरादिव्यादिपीडने दुष्टग्रहादिभीतौ च दुर्निमित्तादिभीषणि अस्त्रशस्त्र च पातु मां क्रौञ्चरन्दकृत् यः सुब्रह्मण्यकवचम् इष्टसिद्धिप्रदं पठेत् तस्य तापत्रयं नास्ति सत्यं सत्यं वदाम्यहं धर्मार्थी लभते धर्मम् अर्थार्ति चार्थमाप्नुयात् लभते कामं मोक्षार्थी मोक्षमाप्नुयात् यत्र यत्र जपेत् भक्त्या तत्र सन्निहितो गुहः पूजाप्रतिष्ठा काली च जपकाली पटेदिदं तेषामेव फलावाप्ति महापातकनाशनम् यः पटे भक्त्या नित्यं देवस्य सन्निधौ இத்தி குமாரதந்திரே கௌசிக பிரஷ்னே மஹாசம்ஹிதாயம் ஸ்ரீ சுப்பிரமணிய கவச்ச ஸ்தோத்திரம் சம்பூர்ணம் ஸ்ரீ குரு ப்யூ நமஹ நாம் இந்த தினத்தில் சுப்பிரமணிய மங்களஸ்தோத்ரம் பாராயணம் செய்யலாம் இதுல சுப்பிரமணிய மங்களஸ்தோத்திரம் என்றும் சுப்பிரமணிய மங்களாஷ்டகம்னு ரெண்டு ஸ்தோத்திரம் இருக்கு ரெண்டுத்தையுமே நம்ம இந்த தினத்துல பாராயணம் செய்து பலன் பெறுவோம் ஸ்ரீ சுப்பிரமணிய மங்கள ஸ்தோத்திரம் ஸ்ரீ கணேசாய நமஹ मङ्गलं देवदेवाय राजराजाय मङ्गलं मङ्गलं नाथनाथाय कालकालाय मङ्गलं मङ्गलं कार्तिकेयाय गङ्गापुत्राय मङ्गलं मङ्गलं जिष्णुजेशाय वल्लीनाथाय मङ्गलं मङ्गलं शम्भुपुत्राय जयन्तीशाय मङ्गलं मङ्गलं सुकुमाराय य सुब्रह्मण्याय मङ्गलम् मङ्गलं तारकजिते गणनाताय मङ्गलं मङ्गलं शक्तिहस्ताय वह्निजाताय मङ्गलं मङ्गलं बाहुलेयाय महासेनाय मङ्गलं मङ्गलं स्वामिनाथाय मङ्गलं शरजन्मणि अष्टनेत्रपुरीशाय षण्मुखायस्तु मङ्गलं कमला सनवागीश वरदायास्तु मङ्गलम् श्रीगौरीगर्भजाताय श्रीकण्ठतणयाय च श्रीकान्तभागिनेयाय श्रीमस्कन्दाय मङ्गलम् श्रीवल्लीरमणायात श्रीकुमाराय मङ्गलम् श्रीदेवसेनाकान्ताय श्रीविशाखाय मङ्गलम् मङ्गलम् पुण्यरूपाय पुण्यश्लोकाय मङ्गलम् मङ्गलम् पुण्ययशसे मङ्गलम् पुण्यतेजसे ുബ്രഹ്മണ്യയ നമുബ്രഹ്മണ്ള സ്ത്രോത്രം സമ്പൂർണംഭ്യോ നമ സർവമു തരവല്ല ശ്രീ സുബ്രഹ്മണ്യ മംഗളാഷ്ടകം शिवयो शिवयोसूनुजायास्तु श्रितमन्दारशाकिने शिकिवर्यातुरङ्गाय सुब्रह्मण्याय मङ्गलम् भक्ताभीष्टप्रदायास्तु भवमोघविनाशिने राजराजादिवन्द्याय रणधीराय मङ्गलम् शूरपद्मादिदैतेय तमिस्रकुलबाणवे तारकासुरकालाय बालकायास्तु मङ्गलम् वल्ली ी वदनराजीव मधुपाय महात्मनि उल्लसन्मणि कोटीरबासुरायास्तु मङ्गलम् कन्दर्पकोटिलावण्यनिधये कामदायिनि कुलिशायुधहस्ताय कुमारायास्तु मङ्गलम् मुक्ताहारलसत्कुण्डराजये मुक्तिदायिने देवसेनासमेताय दैवतायास्तु मङ्गलम् कणकाम्बरसंशोभिकटये कलिहारिणि कमलापतिवन्द्याय कार्तिकेयाय मङ्गलं शरकाननजाताय शूराय शुभदायिने शीतभानुसमास्याय शरण्यायस्तु मङ्गलं मङ्गलाष्टकमेतन्ये महासेनस्य मानवाः पठन्ति प्रत्यहं भक्त्या प्राप्नुयुस्ते परां श्रियम् नित्योत्सवो भवत्येषां नित्यं श्रीनित्यमङ्गलम् येषां हृदिस्थो भगवान्मङ्गलाय तनं गुहः राजादिराजवेशाय राजत्कोमलपाणयै राजीवचारुनेत्राय सुब्रह्मण्याय मङ्गलम् इति श्रीसुब्रह्मण्यमङ्गलाष्टकं सम्पूर्णं श्रीगुरुभ्यो नमः